हरिहराष्टकम् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष एव अद्वैतभावार्पितकेलिकायम् वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैति बाढम् इत्यादराध्यासगविसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीललितानुकारी परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपम् अन्योन्यकायाक्षविकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहारिहरस्वरूपं पर्यन्तभीमा गुणभेदृष्टिर्मा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभं वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं वन्दामहेहारिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वादेपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिष्यैश्च हरो हरेश्च सौहार्दसीमानमुपैतिबाढम् इत्यादराध्यासगवीसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीलललितानुकारी पर गौरी गुरुतापहारी सरस्वती सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपं अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं हरिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वादेपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैति बाढम् इत्यादराध्यासगवीसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीललितानुकारी पर त्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपं अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा गुणभेदृष्टिर्मा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं वन्दामहेहारिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैति बाढम् इत्यादराध्यासगविसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीलललितानुकारी पर गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपं अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीवसत्यापयितुं निरूढं वन्दामहेहारिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिष्यैश्च हरो हरेश्च सौहार्दसीमानमुपैतिबाढम् इत्यादराध्यासगवीसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीललितानुकारी परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहे हारिहरस्वरूपं अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यम् उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं हरिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिष्यैश्च हरो हरेश्च सौहार्दसीमानमुपैतिबाढम् इत्यादराध्यासगवीसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीललितानुकारी परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपम् अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं हरिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारवे स्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वादेपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैतिबाढम् इत्यादराध्यासगविसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीलललितानुकारी परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपम् अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा गुणभेदृष्टिर्मा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं हरिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैति बाढम् इत्यादराध्यासगविसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीललललितानुकारी परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपम् अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यम् उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं वन्दामहेहारिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिष्यैश्च हरो हरेश्च सौहार्दसीमानमुपैतिबाढम् इत्यादराभ्यासगवीसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् लक्ष्मीललितानुकारी परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपं अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं हरिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैति बाढम् इत्यादराध्यासगविसुगीतं वन्दामहेहारिहरस्वरूपम् परत्र गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहे हारिहरस्वरूपं अन्योन्यकायाक्ष विकल्पितेन श्यामेन गौरेण च रोचिषाढ्यम् उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं हरिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारभिस्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् एकत्र शृङ्गाररसानुविद्धं परत्र वैराग्यपथाधिरूढं परस्परस्नेहदृगेकदृश्यं वन्दामहेहारिहरस्वरूपम् उपासना कोटिकथा न केऽपि द्वैतोपसर्गस्य जिहीर्ष अद्वैतभावार्पितकेलिकायं वन्दामहेहारिहरस्वरूपं हरिर्हरिस्यैश्च हरो हरेश्च सौहार्दसीमानमुपैति बाढम् इत्यादराध्यासगविसुगीतं वन्दामहेहारिहरस्वरूपम् एकत् गौरी गुरुतापहारी सरस्वतीगीतगुणप्रवाहं वन्दामहेहारिहरस्वरूपं गाङ्गैस्तरङ्गैरधऊर्ध्वशोभि विशेषितं शेषविजृम्भितेन शङ्खावदानाकलनासुकल्यं वन्दामहेहारिहरस्वरूपं अन्योन्यकायाक्षविकल्पितेन श्यामेन गौरेण च रोचिषाढ्यं उत्सर्पि गङ्गा यमुनोर्मिषस्थं वन्दामहेहरिहरस्वरूपं पर्यन्तभीमा गुणभेदृष्टिर्मा भूच्च नौ मायिकविग्रहेऽपि इत्युल्लसद्वर्णविपर्ययाभम् वन्दामहेहारिहरस्वरूपं नवस्तुतो ब्रह्मणि कल्पितेषु मायावतारेषु विधावकाशः इतीव सत्यापयितुं निरूढं वन्दामहेहारिहरस्वरूपम् एतन्मायिकनामरूपरचना प्राग्भारवे स्फूर्जितम् सत्यं वा नृतमेव वेत्युभयथा वा देपवादास्पदं सिद्धान्तं सुधियां हृदि प्रथयतुं द्वैधावसानायितं शान्तं हारिहरस्वरूपमवतात् संसारभीतेर्जगत् शान्तं हारिहरस्वरूपमवतात् संसारभी तेर जगत श्री दुर्गा प्रसाद द्विवेदी विरचित हरिहराष्टकम संपूर्णम प्रिय दर्शकों एकादशी के दिन इस स्तोत्र का पाठ श्रवण करने से सुख शांति और संपूर्ण संकटों का नाश होता है यदि इसी प्रकार के वीडियो सुनना चाहते हैं तो हमारे चैनल को शेयर करें सब्सक्राइब करें मिलते हैं एक और वीडियो में हर हर महादेव